ॐ ह्रां सूर्याय नमः। ॐ ह्रीं भानवे नमः। ॐ ह्रूदिवाकराय नमः। ॐ ह्रैं प्रभाकराय नमः। आदित्याय नमः। ॐ भास्कराय नमः। उदेतु भास्करो देव स्वर्णरश्मिप्रभाकरः। प्रभाते मम चित्तेऽस्मिन् तेजः शान्तिं प्रयच्छतु। अरुणोदयसम्पन्नं दिव्यदीप्तं दिवाकरं ध्यायामि हृदि भक्त्या तं लोकचक्षुः सनातनम्। रक्ताम्बरधरं देवं रथस्थं लोकभास्करम्। सप्ताश्ववाहनं वन्दे प्रभाते प्रभुमव्ययम्। भानुं भास्वररूपं तं करुणारसपूरितं हृदि ध्यायामि देवेशं जीवनप्राणदायकम्। दीप्तांशो विश्वनाथ त्वं चेतसः पद्ममाश्रय। दुःखदारिद्र्यतापांश्च क्षिप्रं नाशय भास्कर। सुवर्णमण्डलमध्यस्थं चिदानन्दमयं विभुं ध्यायन् प्रातः समुत्थाय लभते शान्तिमुत्तमाम्। किरणैः पावनैर्देव सर्वलोकप्रदीपक। मम बुद्धिं प्रसादेन धर्ममार्गे नियोजय। आदित्य सर्वभूतानां चेतनाशक्तिरूपधृक्। तस्य स्मरणमात्रेण जागर्ति शुभदर्शना। प्रातःकाले नमस्तुभ्यं सहस्रकिरणोज्ज्वल। आयुः श्रीं बलमेधां च भक्तेभ्यो देहि भास्कर। तमोहरं जगन्नाथं पद्महस्तं प्रभाकरं। स्मरामि सततं देवं सर्वमङ्गलकारकम्। प्रभाकर प्रभो देव लोकानुग्रहकारक। उषःकाले ममात्मानं पुण्यतेजसा पूरय। अरुणार्कप्रभं शान्तं कमलासनवल्लभं भक्तहृत्पद्मनिलयं सूर्यदेवं नमाम्यहम्। यस्य स्मृत्या प्रभाते वै नश्यन्ति विघ्नसञ्चया। वर्धते च मनः शुद्धि स सूर्यः पातु मां सदा। उदयं ते निरीक्ष्याहं भक्त्या युक्तः समाहितः। आयुः प्रज्ञां यशो धैर्यं त्वत्तः प्राप्नुयाम्यहम्। सहस्रांशो जगद्वन्द्य त्रैलोक्यतिमिरापः। करुणाकिरणैर्देवं मम मार्गं प्रकाशय। भास्कराय नमस्तुभ्यं जीवनोदय हेतवे। सत्यं शौचं दया शान्तिं देहि मे दिव्यदर्शनम्। स्वर्णबिम्बं महातेजः सर्वलोकैकचक्षुषं। प्रभाते ध्यायते यस्तु तस्य सिद्धिर्न दूरतः। दीप्तमण्डलं मध्यस्थं वेदमूर्तिं सनातनं। सवितारं नमस्यामि ज्ञानभक्तिप्रदायकम्।
अरुणप्रभया युक्तं विश्वमङ्गलकारकम् प्रभातसमये देवं सूर्यनारायणं भजे। यस्य रश्मिप्रभावेण प्रस्फुरन्ति दिशो दश तं नमामि जगन्नाथं चेतनाप्रेरकं विभुम्। प्रातः सूर्यं स्मरन् भक्तः पापचिन्ता विवर्जितः धैर्यमुत्साहसम्पन्नो भवति प्रभु कृपया। आलोकयतु मे नित्यं हृदयान्तर्गतं तमः ज्ञानदीपप्रदः सूर्य करुणामृतवर्षणः। उषसि प्रस्फुरद्दीप्तं रक्तकाञ्चनसन्निभं ध्यायामि लोकनाथं तं सूर्यनारायणं विभुम्। यस्य तेजः समाश्रित्य जीवति सकलं जगत्। भानुर्भवतु मे नित्यं बुद्धिशुद्धिप्रदायकः हृदि भक्तिं परां शान्तिं धर्मनिष्ठां च देहि मे। अन्धकारं विनिर्जित्य चेकसः प्येषसञ्चयं प्रकाशय मम मार्गं सहस्रांशो दयानिधे। सविता सर्वलोकानां प्राणशक्तिस्वरूपकः तव स्मरणमात्रेण जागर्ति शुभचेतना। अरुणोदयसमायुक्तं पद्मगर्भसमप्रभा। उदेतु भास्करो देव स्वर्णरश्मिप्रभाकरः प्रभाते मम चित्तेऽस्मिन् तेजः शान्तिं प्रयच्छतु। अरुणोदयसम्पन्नं दिव्यदीप्तं दिवाकरं ध्यायामि हृदि भक्त्या तं लोकचक्षुः सनातनम्। रक्ताम्बरधरं देवं रथस्थं लोकभास्करम्। सप्ताश्ववाहनं वन्दे प्रभाते प्रभुमव्ययम्। भानुं भास्वररूपं तं करुणारसपूरितं हृदि ध्यायामि देवेशं जीवनप्राणदायकम्। दीप्तांशो विश्वनाथ त्वं चेतसः पद्ममाश्रय दुःखदारिद्र्यतापांश्च क्षिप्रं नाशय भास्कर। सुवर्णमण्डलमध्यस्थं चिदानन्दमयं विभुं ध्यायन् प्रातः समुत्थाय लभते शान्तिमुत्तमाम्। किरणैः पावनैर्देव सर्वलोकप्रदीपक मम बुद्धिं प्रसादेन धर्ममार्गे नियोजय। आदित्यः सर्वभूतानां चेतनाशक्तिरूपधृक् तस्य स्मरणमात्रेण जागर्ति शुभदर्शना। प्रातः काले नमस्तुभ्यं सहस्रकिरणोज्ज्वल आयुः श्रीं बलमेधां च भक्तेभ्यो देहि भास्कर। तमोहरं जगन्नाथं पद्महस्तं प्रभाकरं स्मरामि सततं देवं सर्वमङ्गलकारकम्। प्रभाकर प्रभो देव लोकानुग्रहकारक उषःकाले ममात्मानं पुण्यतेजसा पूरय। अरुणार्कप्रभं शान्तं कमलासनवल्लभं भक्तहृत्पद्मनिलयं सूर्यदेवं नमाम्यहम्। यस्य स्मृत्या
पुनः प्राप्नुयाम्यहम् सहस्रांशो जगद्वन्द्य त्रैलोक्यतिमिरापः करुणाकिरणैर्देव मम मार्गं प्रकाशय भास्कराय नमस्तुभ्यं जीवनोदय हेतवे सत्यं शौचं दया शान्तिं देहि मे दिव्यदर्शनम् स्वर्णबिम्बं महातेजः सर्वलोकैकचक्षुषम् प्रभाते ध्यायते यस्तु तस्य सिद्धिर्न दूरतः दीप्तमण्डलं मध्यस्थं वेदमूर्तिं सनातनम् सवितारं नमस्यामि ज्ञानभक्तिप्रदायकम् अरुणप्रभया युक्तं विश्वमङ्गलकारकम् प्रभातसमये देवं सूर्यनारायणं भजे यस्य रश्मिप्रभावेण प्रस्फुरन्ति दिशो दश तं नमामि जगन्नाथं चेतनाप्रेरकं विभुम् प्रातः सूर्यं स्मरन् भक्त पापचिन्ता विवर्जितः धैर्यमुत्साहसम्पन्नो भवति प्रभु कृपया आलोकयतु मे नित्यं हृदयान्तर्गतं तमः ज्ञानदीपं प्रदः सूर्य करुणामृतवर्षणः उषसि प्रस्फुरद्दीप्तं रक्तकाञ्चनसन्निभं ध्यायामि लोकनाथं तं सूर्यनारायणं विभुम् प्रभातकिरणैर्दिव्यै आवितं भुवनत्रयं यस्य तेजः समाश्रित्य जीवति सकलं जगत् भानुर्भवतु मे नित्यं बुद्धिशुद्धिप्रदायकः हृदि भक्तिं परां शान्तिं धर्मनिष्ठां च देहि मे अन्धकारं विनिर्जित्य चेकसः क्लेशसञ्चयं प्रकाशय मम मार्गं सहस्रांशो दयानिधे सविता सर्वलोकानां प्राणशक्तिस्वरूपकः तव स्मरणमात्रेण जागर्ति शुभचेतना अरुणोदयसमायुक्तं पद्मगर्भसमप्रभा उदेतु भास्करो देव स्वर्णरश्मिप्रभाकरः प्रभाते मम चित्तेऽस्मिन् तेजः शान्तिं प्रयच्छतु अरुणोदयसम्पन्नं दिव्यदीप्तं दिवाकरं ध्यायामि हृदि भक्त्या तं लोकचक्षुः सनातनम् रक्ताम्बरधरं देवं रथस्थं लोकभास्करम् सप्ताश्ववाहनं वन्दे प्रभाते प्रभुमव्ययम् भानुं भास्वररूपं तं करुणारसपूरितं हृदि ध्यायामि देवेशं जीवनप्राणदायकम् दीप्तांशो विश्वनाथ त्वं चेतसः पद्ममाश्रय दुःखदारिद्र्यतापांश्च क्षिप्रं नाशय भास्कर सुवर्णमण्डलमध्यस्थं चिदानन्दमयं विभुं ध्यायन् प्रातः समुत्थाय लभते शान्तिमुत्तमाम् किरणैः पावनैर्देव सर्वलोकप्रदीपक मम बुद्धिं प्रसादेन धर्ममार्गे नियोजय आदित्य सर्वभूतानां चेतनाशक्तिरूपधृक् तस्य स्मरणमात्रेण जागर्ति शुभदर्शन
प्रातःकाले नमस्तुभ्यं सहस्रकिरणोज्ज्वल आयुः श्रीं बलमेधां च भक्तेभ्यो देहि भास्कर तमोहरं जगन्नाथं पद्महस्तं प्रभाकरं स्मरामि सततं देवं सर्वमङ्गलकारकम् प्रभाकर प्रभो देव लोकानुग्रहकारक उषःकाले ममात्मानं पुण्यतेजसा पूरय अरुणार्कप्रभं शान्तं कमलासनवल्लभं भक्तहृत्पद्मनिलयं सूर्यदेवं नमाम्यहम् यस्य स्मृत्या प्रभाते वै नश्यन्ति विघ्नसञ्चया वर्धते च मनः शुद्धि स सूर्यः पातु मां सदा उदयं ते निरीक्ष्याहं भक्त्या युक्तः समाहितः आयुः प्रज्ञां यशो धैर्यं त्वत्तः प्राप्नुयाम्यहम् सहस्रांशो जगद्वन्द्य त्रैलोक्यतिमिरापः करुणाकिरणैर्देवं मम मार्गं प्रकाशय भास्कराय नमस्तुभ्यं जीवनोदयहेतवे सत्यं शौचं दया शान्तिं देहि मे दिव्यदर्शनम् स्वर्णबिम्बं महातेजः सर्वलोकैकचक्षुषं प्रभाते ध्यायते यस्तु तस्य सिद्धिर्न दूरतः दीप्तमण्डलं मध्यस्थं वेदमूर्तिं सनातनं सवितारं नमस्यामि ज्ञानभक्तिप्रदायकम् अरुणप्रभया युक्तं विश्वमङ्गलकारकम् प्रभातसमये देवं सूर्यनारायणं भजे यस्य रश्मिप्रभावेण प्रस्फुरन्ति दिशो दश तं नमामि जगन्नाथं चेतनाप्रेरकं विभुम् प्रातः सूर्यं स्मरन् भक्तः पापचिन्ता विवर्जितः धैर्यमुत्साहसम्पन्नो भवति प्रभुकृपया आलोकयतु मे नित्यं हृदयान्तर्गतं तमः ज्ञानदीपप्रदः सूर्यः करुणामृतवर्षणः उषसि प्रस्फुरद्दीप्तं रक्तकाञ्चनसन्निभं ध्यायामि लोकनाथं तं सूर्यनारायणं विभुम् प्रभातकिरणैर्दिव्यै आवितं भुवनत्रयं यस्य तेजः समाश्रित्य जीवति सकलं जगत् भानुर्भवतु मे नित्यं बुद्धिशुद्धिप्रदायकः हृदि भक्तिं परां शान्तिं धर्मनिष्ठां च देहि मे अन्धकारं विनिर्जित्य चेकसः भेषसञ्चयं प्रकाशय मम मार्गं सहस्रांशो दयानिधे सविता सर्वलोकानां प्राणशक्तिस्वरूपकः तव स्मरणमात्रेण जागर्ति शुभचेतना अरुणोदयसमायुक्तं पद्मगर्भसमप्रभा उदेतु भास्करो देव स्वर्णरश्मिप्रभाकरः प्रभाते मम चित्तेऽस्मिन् तेजः शान्तिं प्रयच्छतु अरुणोदयसम्पन्नं दिव्यदीप्तं दिवाकरं ध्यायामि हृदि भक्त्या तं लोकचक्षुः सनातनम् रक्ताम्बरधरं देवं रथस्थं लोकभास्करम्
वन्दे प्रभाते प्रभुमव्ययम् भानुं भास्वररूपं तं करुणारसपूरितं हृदि ध्यायामि देवेशं जीवनप्राणदायकम् दीप्तांशो विश्वनाथ त्वं चेतसः पद्ममाश्रय दुःखदारिद्र्यतापांश्च क्षिप्रं नाशय भास्कर सुवर्णमण्डलमध्यस्थं चिदानन्दमयं विभुं ध्यायन् प्रातः समुत्थाय लभते शान्तिमुत्तमाम् किरणैः पावनैर्देव सर्वलोकप्रदीपक मम बुद्धिं प्रसादेन धर्ममार्गे नियोजय आदित्य सर्वभूतानां चेतनाशक्तिरूपधृक् तस्य स्मरणमात्रेण जागर्ति शुभदर्शना प्रातःकाले नमस्तुभ्यं सहस्रकिरणोज्ज्वल आयुः श्रीं बलमेधां च भक्तेभ्यो देहि भास्कर तमोहरं जगन्नाथं पद्महस्तं प्रभाकरं स्मरामि सततं देवं सर्वमङ्गलकारकम् प्रभाकर प्रभो देव लोकानुग्रहकारक उषःकाले ममात्मानं पुण्यतेजसा पूरय अरुणार्कप्रभं शान्तं कमलासनवल्लभं भक्तहृत्पद्मनिलयं सूर्यदेवं नमाम्यहम् यस्य स्मृत्या प्रभाते वै नश्यन्ति विघ्नसञ्चया वर्धते च मनः शुद्धि स सूर्यः पातु मां सदा उदयं ते निरीक्ष्याहं भक्त्या युक्तः समाहितः आयुः प्रज्ञां यशो धैर्यं त्वत्तः प्राप्नुयाम्यहम् सहस्रांशो जगद्वन्द्य त्रैलोक्यतिमिरापः करुणाकिरणैर्देव मम मार्गं प्रकाशय भास्कराय नमस्तुभ्यं जीवनोदय हेतवे सत्यं शौचं दया शान्तिं देहि मे दिव्यदर्शनम् स्वर्णबिम्बं महातेजः सर्वलोकैकचक्षुषं प्रभाते ध्यायते यस्तु तस्य सिद्धिर्न दूरतः दीप्तमण्डलं मध्यस्थं वेदमूर्तिं सनातनं सवितारं नमस्यामि ज्ञानभक्तिप्रदायकम् अरुणप्रभया युक्तं विश्वमङ्गलकारकम् प्रभातसमये देवं सूर्यनारायणं भजे यस्य रश्मिप्रभावेण प्रस्फुरन्ति दिशो दश तं नमामि जगन्नाथं चेतनाप्रेरकं विभुम् प्रातः सूर्यं स्मरन् भक्त पापचिन्ता विवर्जिता धैर्यमुत्साहसम्पन्नो भवति प्रभु कृपया आलोकयतु मे नित्यं हृदयान्तर्गतं तमः ज्ञानदीप प्रदः सूर्य करुणामृतवर्षणः उषसि प्रस्फुरद्दीप्तं रक्तकाञ्चनसन्निभं ध्यायामि लोकनाथं तं सूर्यनारायणं विभुम् प्रभातकिरणैर्दिव्यै आवितं भुवनत्रयं यस्य तेजः समाश्रित्य जीवति सकलं जगत् भानुर्भवतु मे नित्यं बुद्धिशुद्धिप्रदायकः हृदि भक्तिं परां
शान्तिं धर्मनिष्ठां च देहि मे अन्धकारं विनिर्जित्य चेकसः सञ्चयं प्रकाशय मम मार्गं सहस्रांशो दयानिधे सविता सर्वलोकानां प्राणशक्तिस्वरूपकः तव स्मरणमात्रेण जागर्ति शुभचेतना अरुणोदयसमायुक्तं पद्मगर्भसमप्रभा